अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। लोकमातुः अहिल्याबाई होल्कर इत्येतस्याः 300तम जयन्ती समारोहः अद्य। प्रधानमन्त्री नरेन्द्र मोदी भोपाल नगरे महिला शक्तीकरण महासम्मेलने कुर्यात् सहभागिताम्। अनेकासां विकास परियोजनानां कुर्यात् असौ शुभारम्भम्। विदेशेषु पाकिस्तानं विरुध्य भारतस्य कूटनीतिकः जयः। शशि थरूर इत्येतत् पक्षतः वास्तविकस्थितेः उपस्थापनानन्तरं पाकिस्ताने सञ्जातमृत्युमालक्ष्य सहानुभूतिकथनं प्रति स्वीकृतवान् कोलम्बियादेशः। पाकिस्तान सीमावर्तिषु राज्येषु अद्य ऑपरेशन शील्ड इत्येतस्य विशेषाभियानस्य अन्तर्गतं समायोजितं स्यात् मॉक ड्रिल इत्येतत्। केन्द्रीय गृहमन्त्रालयस्य निर्देशानुसारं निरीक्षिता भवेत् सुरक्षिता व्यवस्था अपि। प्रशासनस्य शतदिवसपूर्त्यवसरे दिल्ल्याः भाजपा प्रशासनम् अद्य प्रकाशयेत् प्रगतिवृत्तम्। मुख्यमन्त्रिपदासीना रेखा गुप्ता इत्येषा कथयत् परिवर्तनं प्रति प्रतिबद्धतायाः प्रमाणभूतमस्ति प्रशासनस्य कार्यजातम्। विदेशवार्तायां संयुक्तराज्य अमेरिकादेशे वैदेशिक स्टील इति धातोः आयाते द्विगुणितं वाणिज्यिकं करं प्रवर्तयेत् ट्रम्प इत्यसौ। प्रतिशतं 50 मितस्य टैरिफ इत्येतस्य उद्घोषणम्। वाणिज्यिक करसंग्रहणस्य संवर्धनस्य अस्ति आशंका। इदानीं वार्ताः विस्तरेण। लोकमातुः देव्याः अहिल्याबाई होल्कर इत्येतस्याः 300तम्याः जयन्त्याः अवसरे प्रधानमन्त्री नरेन्द्र मोदी मध्यप्रदेशस्य प्रवासम् अद्य कुर्यात्। प्रधानमन्त्री तत्र लोकमाता देवी अहिल्याबाई महिला शक्तीकरण महासम्मेलने सहभागितां कुर्यात्। अथ च असौ भोपालनगरे विविधानां विकासपरियोजनानाम् उद्घाटनं शिलान्यासं च कुर्यात्। प्रधानमन्त्री अत्रावसरे एकां सार्वजनिकां सभामपि सम्बोधयेत्। कार्यक्रमे 2 लक्षाधिकाः महिलाः सम्मिलिताः भवेयुः इति सम्भावना कथ्यमाना अस्ति। प्रधानमन्त्री नरेन्द्र मोदी गतदिने कानपुरनगरे 645 कोटि मुद्रायाः 15 परियोजनानाम् उद्घाटनं शिलान्यासं च कृतवान्। अत्रान्तरे मेट्रो पन्की जवाहर खुर्जी घाटमपुर विद्युत् परियोजनानां लोकार्पणं सञ्जातम्। तत्रैव बिठूर क्षेत्रे अग्निशमन केन्द्रस्य आवासीय परिसरं यमुना एक्सप्रेस इत्याख्ये क्षेत्रे स्थात्रस्य उद्घाटनमपि प्रधानमन्त्री कृतवान्। एतदतिरिच्य प्रधानमन्त्री नरेन्द्र मोदी नयागंज स्थलात् कानपुर स्थात्रं यावत् मेट्रो रेलयानस्य सञ्चालनं हरितध्वजं प्रदर्श्य समारब्धवान्। प्रधानमन्त्री नरेन्द्र मोदी तत्र आयुष्मान वयवन्दना इत्येतस्याः योजनायाः लाभार्थिभ्यः पत्राणि अथ ग्रामीणाजीविका मिशन इत्येतस्य अभियानस्य लाभार्थिभ्यः राशिपत्रमपि वितरितवान्। अत्रावसरे प्रधानमन्त्री मोदी तत्र आयोजिताम् एकां जनसभामपि सम्बोधितवान्। पहलगाम हमले के कारण मुझे अपना कानपुर दौरा रद्द करना पड़ा। पहलगाम के कायरना आतंकी हमले में हमारे कानपुर के बेटे शुभम द्विवेदी ने भी इस बर्बरता का वो शिकार हुए। बेटी ऐशन्या की वो पीड़ा, हमारी बहनों बेटियों का वही आक्रोश ऑपरेशन सिंदूर के रूप में पूरी दुनिया ने देखा है। तत्रैव कानपुर नगरात् प्राक् प्रधानमन्त्री नरेन्द्र मोदी गतदिने बिहार यात्रावधौ
तत्र प्रायः 50,000,000,000 महत्वपूर्णानां विकासपरियोजनानाम् आधारशिलां स्थापितवान्, उद्घाटनं च कृतवान्। एतासु परियोजनासु आधारभूतसंरचना, स्वास्थ्य, शिक्षा, रेलाजीविका सम्बद्धाः परियोजनाः समाहिताः सन्ति। एताः हि परियोजनाः बिहारराज्यस्य समग्रविकासं, क्षेत्रीयां समृद्धिं च संवर्धयिष्यन्ति। अत्रान्तरे प्रधानमन्त्री तत्र काराकट् इत्यत्र स्थले एकां विशालजनसभामपि सम्बोधितवान्। अभी पहलगाम में जम्मू कश्मीर में आतंकी हमला हुआ था। हमारे कितने निर्दोष नागरिक मारे गए। इस जघन्य आतंकी हमले के बाद, एक दिन के बाद मैं बिहार आया था और मैंने बिहार की धरती से देश को वादा किया था, वचन दिया था, बिहार की धरती पर आतंक के आकाओं के ठिकानों को मिट्टी में मिला दिया जाएगा। कोलंबिया प्रशासनेन आधिकारिकतया स्वीयं प्राक्तनं वक्तव्यं प्रतिस्वीकृतं, यत्र तेन भारतीयाक्रमणस्य अनन्तरं पाकिस्ताने सञ्जातमृत्युमालक्ष्य वेदनापरं वचनम् अभिव्यक्तमासीत्। कोलंबिया प्रशासनस्य एतद् वक्तव्यमालक्ष्य सर्वदलीय प्रतिनिधिमण्डलस्य नेतृत्वं कुर्वन् शशि थरूर् इत्येषः चिन्तां प्रकटितवान् आसीत्। तावत् भारतस्य सर्वदलीय प्रतिनिधिमण्डलेन समं मेलनानन्तरं कोलंबिया देशस्य उपविदेशमन्त्रिपदासीना योलाण्डा विलाविसेनियो इत्येषा उक्तवती यत् वयम् अद्य कश्मीरविषये यदपि स्पष्टीकरणं प्राप्तवन्तः, वास्तविकस्थितिसङ्घर्षविषये यादृशीं विस्तृतसूचनां प्राप्तवन्तः, तदाधारेण वयं संवादं यथावस्थं कर्तुं शक्नुमः इति। केन्द्रीय गृहमन्त्रालयस्य निर्देशे पाकिस्तान सीमावर्तिषु राज्येषु शील्ड इत्यस्य अभियानस्य अन्तर्गतं मॉक ड्रिल इति पूर्वाभ्यासक्रमः आयोजितः भवेत्। एषः पूर्वाभ्यासक्रमः 5 राज्येषु एकस्मिन् च केन्द्रशासितप्रदेशे आयोजितः भवेत्। एतेषु जम्मूकश्मीर, पंजाब, राजस्थान, गुजरात, हरियाणा, चण्डीगढ़ इत्येते प्रदेशाः सम्मिलिताः सन्ति। संस्कृति मंत्रालयेन अथ साहित्य अकादमी द्वारा राष्ट्रपति भवने आयोजितस्य 2 दिवसीय साहित्य सम्मेलनस्य गतदिने समापनम् अभवत्। एतस्मिन् सम्मेलने विभिन्नेषु विषयेषु कविसम्मेलनं, वैश्विक परिप्रेक्ष्ये भारतीय साहित्यस्य नवदिशादि विषयान् समेत्य विभिन्नानि सत्राणि आयोजितानि। साहित्य कितना बदल गया है इत्येतस्मिन् विषये आयोजितस्य साहित्यिक सम्मेलनस्य एतस्य समापनसत्रे देवी अहिल्याबाई होल्कर इत्येतस्याः 300तम जन्मजयन्तीमुपलक्ष्य तदीयं जीवनवृत्तं प्रस्तुतं गतम्। अत्रान्तरे प्रभूतसंख्यायां श्रोतारः, साहित्यकाराः अहिल्याबाई इत्येतस्याः प्रेरणादायकं जीवनवृत्तं प्रशंसितवन्तः। केन्द्रीय गृहमन्त्री अमित शाहः पुंछ इत्यत्र सीमा सुरक्षाबलस्य स्थात्रं निरीक्षितवान्, अथ वीरैः सह संवादमपि कृतवान्। सीमा सुरक्षाबलस्य वीरैः सह संवादक्रमे केन्द्रीय गृहमन्त्री अमित शाहः उक्तवान् यत् सिन्दूराभियाने स्वपरम्पराः निर्वहद्भिः वीरैः विशेषतः जम्मू, राजस्थान, कच्छ क्षेत्रवर्ति सीमायां सावधानतया सीमायाः सुरक्षा कृता इति। ऑपरेशन सिंदूर के घटनाक्रम में अपनी परंपराओं को बनाए हुए जम्मू फ्रंटियर के बीएसएफ के जवान, राजस्थान फ्रंटियर के बीएसएफ के जवान और दूर सुदूर कच्छ की बॉर्डर पर जो जवान तैनात हैं, वो सभी ने पूरी सजगता के साथ सीमा की रक्षा का काम किया। जब पाकिस्तान ने हमारी सीमा और हमारे नागरिक रिहायशी इलाकों में हमला किया, तब जम्मू फ्रंटियर अकेले में लगभग
118 से ज्यादा पाकिस्तान की पोस्टों को तबाह और नुकसान पहुंचाने का काम हमारे बीएसएफ के जवानों ने किया। केन्द्रीय गृहमन्त्री तत्र अमितशाहः जम्मूकश्मीर प्रवासक्रमे पुंछ स्थितं गीताभवनमन्दिरम् अपि गतवान् अथ तत्र पूजार्चनामपि कृतवान्। अत्रावधौ केन्द्रीयमन्त्री स्थानीयैः बलैः सह संवादं कृतवान् अथ पाकिस्तानद्वारा पारेसीम्नि गोलिकाप्रहारकारणेन मन्दिरे जातां क्षतिमपि निरीक्षितवान्। रक्षामन्त्री राजनाथ सिंहः स्वदेशनिर्मितं INS विक्रांत इत्याख्यं योद्धृविमानवाहकपोतम् आरुह्य भारतस्य वर्धमानाः सामुद्रिकक्षमताः प्रख्यापितवान्। INS विक्रांत इत्याख्यः योद्धृविमानवाहकपोतः वर्तमाने अरबसागरे दायित्वं निर्वहति। भारतीय नौसेनायाः INS विक्रांत इत्येतस्य नेतृत्वे सिन्दूराभियाने निर्णायकभूमिका प्रतिपादनस्य सप्ताहेभ्यः अनन्तरं रक्षामन्त्रिणः एषः प्रवासः अभवत्। स्वयात्रावधौ राजनाथ सिंहः अभियानस्य परिचालनपरिणामानां समीक्षां कृतवान् अथ रक्षाक्रमे नियुक्तैः नौसेनाकर्मिभिः सह संवादं कृतवान्। रक्षामन्त्री अत्रान्तरे उक्तवान् यत् अस्माकं सेना न केवलम् आतङ्कवादिभ्यः अपितु तस्य पोषणकर्तृभ्यः अपि स्पष्टसन्देशं सम्प्रेषितवती यत् भारतम् अधुना नैव सहते अपि साक्षात् प्रत्युत्तरति। दिल्ली प्रशासनस्य कार्यकालस्य 100 दिनानि सम्पूरितानि। अत्रान्तरे दिल्ली प्रशासनस्य उपलब्धिमालक्ष्य दिल्ल्याः मुख्यमन्त्रिपदासीना रेखा गुप्ता प्रसन्नतां प्रकटितवती। रेखा गुप्ता उक्तवती यत् दिल्ली प्रशासनं जनतायै अधिकारप्रदानाय सत्यनिष्ठाभावनया कार्यं समाचरति। निश्चितरूपेण विकसितभारतेन समं विकसितदिल्लीप्रदेशः उत्कर्षतां प्राप्य अग्रे वर्धिष्यति। ट्रम्प इत्यसौ विदेशेभ्यः स्टील इति धातोः आयाते संयुक्तराज्यामेरिकादेशे द्विगुणितं वाणिज्यिकं करं प्रवर्तयेत्। प्रतिशतं 50 मितस्य टेरिफ इत्येतस्य उद्घोषणं तत्र जातमस्ति। वाणिज्यिककलहस्य संवर्धनपरा आशंका कथ्यमाना अस्ति। प्रियदर्शकाः, संस्कृतसाप्ताहिककार्यक्रमस्य वार्तावली इत्येतस्य नूतनस्य अङ्कस्य प्रसारणम् अस्मदीयवाहिन्याम् अर्थात् DD न्यूज़ इत्यत्र अद्य सायं 6:30 द्रष्टुं शक्यते। ततः परम् एतस्य च पुनः प्रसारणं रविवासरे प्रातः 7:30 भविष्यति इत्यवधेयम्। क्रोधलोभैर्विनश्यति अन्तिमे वर्षे मम अध्ययनं समाप्तं भवति। तत्र भवान् पठति स्म संस्कृतं वेदान्तम्। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।